प्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलायताक्षी विश्वप्रिये विश्वमनोनुकूली तत्त्वादपत्वं महि सन्निधत्त्वा। ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ఓం ఓం శ్రీ పద్మావతి దేవి నమః. కళ్యాణోత్సవానికి వచ్చినటువంటి భక్తులకు మరియు శ్రీ వెంకటేశ్వర భక్తి ఛానల్ ద్వారా వీక్షిస్తున్నటువంటి భక్త జన సముద్రమునకు శ్రీ పద్మావతి అమ్మవారి యొక్క ఆశీస్సులు. కళ్యాణోత్సవం జరుగుతున్నంతసేపు ఒకరితో ఒకరు మాట్లాడుకోకుండా శ్రద్ధాభక్తులతో అర్చక స్వాములు చేసేటువంటి విధి విధానాలను చూసి స్వామివారి అమ్మవారి యొక్క కృపకు పాత్రులు కండి. మేము సంకల్పం చెప్తాము. మేము సంకల్పం చెప్పినప్పుడు మీరు కూడా మనస్సులోని సంకల్పం చెప్పుకుంటూ మీ యొక్క గోత్రనామములు, మీకు కావలసినటువంటి వారి యొక్క గోత్రనామములు కూడా మనస్సులోని స్మరించుకుంటూ అమ్మవారిని, స్వామివారిని ప్రార్థించండి. శ్రీ గురుభ్యో నమః. హరి ఓం. శుక్లాంబరధరం విష్ణుం శశివర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయేత్ సర్వవిఘ్నోపశాంతయే. యస్వద్వ్రతవక్తాక్ష పారిసజ్జా పరిశ్రితం విఘ్నం నిఘ్నం చ తదం విశ్వక్షీణం సమాక్షయే. గోవింద గోవింద గోవింద. అద్య శ్రీ భగవతో మహాపురుషస్య ఆద్య బ్రహ్మణా విజయ ప్రాప్తి శ్వేతవరహాః కల్పే వైవస్వతమన్వంతరే కలియుగే ప్రథమపాదే జంబూద్వీపే భరతవర్షే భరతఖండే మేరవోః అశ్విన్నవర్తమాని వ్యవహారకే చాంద్రమానేన ప్రభవాది షష్ఠి సంవత్సరాణం మధ్యే శ్రీ విశ్వావసో నామ సంవత్సరే దక్షిణాయనే శరదృతు ఆశ్వీజమాసి కృష్ణపక్షే షష్ఠిభ్యాం వాసరః వాసరస్తు స్థిరవాసరస్థాయాం శుభనక్షత్ర పుబ్బా నక్షత్రయుక్తాయాం శుభనక్షత్ర శుభయోగ శుభకరణ ఏవం గుణ విశేషణ విశిష్టాయాం యస్యాం శుభతిథౌ శ్రీ భగవదాజ్ఞాయ భగవత్కైంకర్యరూపం శ్రీమన్నారాయణ ప్రీత్యర్థం శ్రీ భోగ శ్రీనివాస సమేత శ్రీపద్మావతి దివ్య శ్రీచరణారవిందయోః రాజరాష్ట్ర అభివృద్ధ్యర్థం లోకక్షేమాభివృద్ధ్యర్థం సర్వేషాం మహాజనానాం క్షేమస్థైర్య వీర విజయాయురారోగ్య అష్ట ఐశ్వర్యాభివృద్ధ్యర్థం ధర్మార్థకామ మోక్ష చతుర్విధ ఫల పురుషార్థ సిద్ధ్యర్థం ఇష్టకామ్యార్థ సిద్ధ్యర్థం మనోవాంఛదా ఫలపూర్ణ ఫల సిద్ధ్యర్థం రాజద్వారి సర్వకార్యానుకూల సిద్ధ్యర్థం శ్రీ పద్మావతి పరిపూర్ణ కటాక్ష సిద్ధ్యర్థం శ్రీ పద్మావతి దివ్య శ్రీ చరణారవిందయోః ప్రాతకాల కళ్యాణోత్సవాంగ ఆచార్యముఖేన కారయిష్యే ఇది సంకల్ప్య. ब्रह्म पुनीमहे वैश्वदेवी पुनति देव्यागातु यस्यै बह्वीस्तनुवो वीतपृष्ठाः तया वदन्तः सधमाद्येषु वयज्ञस्यामपतयोर्हीणां वैश्वानरो रश्मिभिर्मा पुनातु वातप्राणेने शिरोमयो भूः द्यावा पृथिवी पयसापयोभिर्तावरे यज्ञे मा पुनीताम् बृहद्भिः सवितस्तुभिः वरजिष्ठैर्देवमन्मभिः अग्ने दक्षैः पुनाहिमायन देवा पुनतायेनापो दिव्यङ्गतः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानीरध्येतिरडभिः सम्भृतकं रथं सर्वकं सपूतमस्नाति स्वधीतं मातरिस्वना पावमानीर्यो अध्येतिरडभिः सम्भृतकं रसं तस्मै सरस्वती दुहे क्षीरकं सर्पिर्मधूतकं पावमाने स्वस्येनेहि सुदुघाहि पयस्वतेहिरडभिः सम्भृतो रतः ब्राह्मणेषु हितं पावमानेर्दिशन्तु नः इमं लोकमधो अमुं कामान् समर्थयन्तु नः देवीर्देवैः समाभृताः पावमाने स्वस्येनेहि सुदुघाहि घृतश्रुतः सम्भृतो रतः ब्राह्मणेषु हितं येन देवा पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यपुनन्तमा प्राजापत्यं पवित्रं चतोद्यामकं हिरण्मयं तेन ब्रह्मविदो वयं भूतं ब्रह्म पुनीमहेन्द्रस्य नीति सहमा पुनातो सोमस्वस्त्यावरुणः समीक्ष्या यमो राजा प्रवृणाभिः पुनातमा जातवेदा मूर्जेन्त्या पुनातो भूर्भुवस्वः तच्छञ्जोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपते देवी स्वस्तिरस्नः स्तिर्मानुषेभ्यः ऊर्ध्वं जिगादभेटं तन्नास्तद्विपदे सञ्चतुष्पदे ओं शान्तिः शान्तिः शान्तिः। शन्नो देवीरभिष्टाय आपो भवन्तु पीतये संजोरभिश्रावन्तु नः। ॐ अम्बयो युञ्जध्वाभिर्जामयो अध्वरीह्यताम् पृञ्चतेर्मधूनापयाः अमूर्य उपसूर्येजाभिर्वासूर्यः सह तानो हिन्वन्त्वध्वरम् अपो देवीरुपह्वये यत्र गावः पिबन्ति नः। सिन्धुभ्यः कर्त्वं हविः अप्स्वान्तरमृतामप्सुभे एषजम् अपामुत प्रशस्तिभिरस्वा भवाथ वाजिनो गावो भवथ वाजिनीः आपोहिष्ठामायो भवस्ताना ऊर्जे दाधातनां महेरणाय चक्षासे यो वः शिवतामोरसस्तस्याभाजे तेहनाः उषतीरेव मातराः तस्मा अरङ्गमाम भोजश्चक्षया आयजिन्वाथ आपो जनयाथा जनः ईशा अनावार्या अणाङ्क्षयन्तेश्चर्षणीनाम् अपोजा आचाविभेषजम् अप्सु मे सोमो अब्रवीदन्तर्विश्वा भेषज अग्निं च विश्वशम्भुवम् आपप्रणीतभेषजं वरोधं तन्वे एवम सन्न आपो धन्वन्याः सुमो सन्तनोऽप्याः सन्नक्षणित्रमा आपस्यमुजा कुम्भ आवृताः शिवानस्सन्तु वार्षिकीः त्वा नमग्न आवाहयातु धानं किमेदिनं त्वं हि ते एव वन्दितो हन्ता तस्योर्बभूविधा आद्यस्य परमे जाता वेदस्तनो वसन् अग्ने एतौलस्य प्रासा आनया तथा नान्विलापयाम् विलापन्तु यातु धाना अत्रिणो ये किमेदिनाः अधेदमग्नेन हविरिन्द्रश्च प्रतिहर्यतम् अग्निपूर्व आराभतां प्रेन्द्रो नदतु बाहुमान् ब्रवीतु सर्वो यातु मानयमस्मीत्येत्याम् तस्या आमदे वीर्यं जातवेद प्रणो ब्रूहि यातु धानान् ऋजक्षः त्वया सर्वे परितप्ता पुरस्तात्त आयन्त प्रब्रुवाणावभेदम् आराभस्तु जातवेदोऽस्माकार्धाय जज्ञिरे। दूतो नो अग्ने भूत्वा या तथा विलापयाम् त्वमग्ने या तथा नानुपाबद्धां यः वाह अधै एषामिन्द्रो वज्रेणापि सेर्षाणि वृश्यतु इदं हविर्या तथा नदीफेणामिवावाहत् इदं स्त्रीपुमानकार्यहसस्तु वताञ्जनाः अयं स्तूपान आगामदिमं स्म प्रतिहर्यताम् बृहस्पतेवते लब्ध्वाग्ने मा विविध्यतम् यातुधानस्य सोमपतिः प्रजान्नयस्त्वच निष्टोबाणस्यापाताय परमक्षतावारम् यत्रे एषामग्ने जनीमानिवेत्थगुः आसदा पत्रिणां जातवेदः तां स्तं ब्रह्माणा वावृधानो जच्चे एषां तदरहामग्ने इदं हविर्या आदधानान्नदीफेणामिवावाहत् य इदं स्त्रीपुमानकार्यहसस्तुवताञ्जनाः अयं स्तूपान आगामदिमं स्म प्रतिहर्यताम् बृहस्पते वसे लब्ध्वाग्ने एषो मा विविध्यतम् यातधानस्य सोमपतिः प्रजान्नयस्त्वच निस्तोभानस्यापाताय परमक्षितावारम् यत्र एषामग्ने जनीमानिवेत्थगुहा आसदा मत्रिणां जातवेदः तां स्तं ब्रह्माणा वावृधानो जच्चे एषां तदरहामग्ने अस्मिन् वसुवसावो धारयन्तीन्द्रः वरुणो मित्रो अग्निः यममा आदित्या उत विश्वे एज देवा उत्तारस्मिन् ज्योतिष धारयन्तु अस्य ते एवा प्रसुज्योतिरस्तु सूर्यो अग्निरुतपाहिरण्यम् सपत्ना अस्मदधारे भवन्तोत्तमन्नाकमधीरोहयेमम् एनेन्द्राय समभारपयांस्युत्तमेन ब्रह्माणा जातवेदः तेन त्वमग्न इह वर्धयेमं सा जातानां श्रेष्ठ्या आधे एच्चेनम् ऐरां यज्ञमुदवर्चोददेहं रायस्फोटामुतचित्तान्यग्ने सपत्ना अस्मदधारे भवन्तोत्तमन्नाकमधीरोहयेमम् अयं देवानामसूरो विराजति वसाहि सत्यावरुणस्य राज्ञाः ततस्परिब्रह्माणा सासादान उग्रस्य मण्योर्दिमन्नायामि नमस्ते राजन् वरुणास्तु मन्यवे विश्वं शुग्रणजगेति दृग्धं सहस्रामण्यान् प्रसोवामि साकं सतंसि एवाति शरदस्तभायं यदुवक्थान् रोतं जिह्वया वृजनं बहु राज्ञस्त्वा सत्यधर्मणो मुञ्चामि वरुणादहं मुञ्चामि त्वा वैश्वानरादर्णवान्महतस्परि जातानुग्रेहावाद ब्रह्मजापाचकीहिनः वषर्ते भूषण्णस्मिन् सूता आवर्यमाहोता आकृणोतु वेधाः शिस्रातान्नार्जितप्राजाता विपर्वाण्यहतां सूता वा उ चतस्रो प्रयसश्चतस्रो भूम्या उत देवागर्भं समैरयन्तं योन्नवन्तु सूतावे सोषाव्योर्नोतु वियोनिं हापयामसि श्रद्धया आशोषणे त्वमवत्त्वं विष्कले सृज नेवा मां तेन पीवासनेवा मज्जस्वाहातम् अवे एतवृष्टसेवाल्लंसने जरायवत्तवेव जरायोपद्यताम् विते एभिनद्विमेहानं वियोनिं विगवीनीके विमातरञ्च पुत्रञ्च विकुमारं जरायुणा वा जरायोपद्यताम् यथा वातो यथा मनो यथा पतन्ति पक्षिणाः एवात्मन्दाजमासदागञ्जरायूणा पता वा जरायोपद्यताम् जरायुज प्रथम उस्त्रियो वृषा वातभ्रजा स्तनयन्नेति वृष्ट्यां स नो मृडात तन्वारुजुगोरुजन्येकमोजस्त्रेधा बीजक्रमे अङ्गे ए अङ्गे ज्योतिषा शस्त्रियानन्नामस्यन्तस्त्वा हविषा विद्धेम अङ्कान् हविषा विधेम यो अग्राभीत्पर्वास्याग्रभीत मुञ्चसेर्शक्त्यावतकासये एनं परस्पररा विवेशा यो अस्य यो अभ्रजावातजायश्च वनस्पतीन् सदतां पर्वातांश्च सम्मे परस्मै गात्राय समस्तवाराय मे सम्मे एजदर्भ्यो अङ्गे एभ्यश्चमस्तु तन्वे हे मम नमस्ते अस्तु विद्युते नमस्ते स्तन इत्नवे नमस्ते अस्तस्माने येन आदूढासे अस्यासि नमस्ते प्रवतो न पाद्यतस्तपस्तमोहासि मृडया आनस्तनोभ्यो मयस्तोकेभ्यस्कृधि प्रवातो न पान्नम एवास्तुभ्यन्नमस्ते हेतये तपोषे च कृण्मः विद्मते धाम परमङ्गुहा यत्सामुद्रे अन्तर्निहितासनाभिः यान्त्वा देवासृजन्त विस्तुषुं गृह्णानासानाय धृष्टुं सा नो मृडविदधे गृणानातस्यै एते नमो अस्तु देवी भगामस्यावर्च आदिश्यधि वृक्षादिवस्त्रजं महाबुध्न इव पर्वातोद्योक्पृष्वा आस्ताम् एषा ते ए राजन् कन्या वधून्नधूयतां जमा सा मातर्पच्छतां गृहे धो भ्रातरधो पितुः एषा ते एकलपारा अजन्तामूते परिदद्मसि। उद्योक्प्रदृष्ट्वा आसाता आसेरष्टस्तमोऽप्यात् असीतस्य ते ब्रह्माणागस्य वस्तकयस्य च अन्तःकोशमेव जामयोऽपि नश्यामि ते भगम्। संस्रावन्तु सिन्धावः संवाताः सम्पातत्रिणाः इमं यज्ञं प्रतिवो मेजुषन्तां संस्राव्येन हविषा जुहोमि। इहैव हवमाजातम इह संस्रावणा उतेमं वर्धयता गिरः। इहैत सर्वो यः पचरस्मिन् तिष्ठतु यारयिः। ये नदीनां संद्रवन्त्युत्सा सस्ततमक्षीताः तेभिर्मे सर्वैः संस्रावैर्धनं संस्रावयामसि। ये सर्पिषः संस्रवन्ति क्षीरस्याचोदकस्या च तेभिर्मे सर्वैः संस्रावैर्धनं संस्रावयामसि। ये सर्पिषः संस्रवन्ति क्षीरस्याचोदकस्या च तेभिर्मे सर्वैः संस्रावैर्धनं संस्रावयामसि। ये एमावास्यां रात्रिमदस्थिर्राजमत्रिणाः अग्निस्त्रीयो यातः सो अस्मभ्यमधिब्रवत्। सीतायाध्याहवरोढस्तेजायाग्निरुपावति सेदम् इन्द्रप्रायच्छत्तदङ्गया आधुचातानम् इदं विष्कन्धं दहत इदं बाधते अत्रिणाहम् अनेन विश्वा आसहेया जातानि विसाक्ष्याः। यदि नोगां हंसि यज्ञस्तुञ्जति पूरुषं तन्त्वातेजेन विद्यामो यथा नोऽसो अवीरः। अमूर्यायन्ति योषितो हिरालोहितवासतः अभ्रातारेव जामयस्तिष्ठन्तः हतवर्चतः। तिष्ठा अपरे तिष्ठा पर उदत्तं तिष्ठ मध्यमे कनिष्ठिका च तिष्ठा च तिष्ठा तिष्ठमणिर्महि तदस्या धमनीनां सहस्रस्य हिराणाम् अस्थिरण्मध्यमा इमाः साकमन्ता अरंसतां परे वस्तिका तावते धनोर्बृहत्यक्रमेत्। तिष्ठा तेलया तासुकं निर्लक्ष्मीं ललां या खण्डिरदातुं सुवामसि। अधया भद्रादानेन प्रजाया अरातन्नयामसि। निरराणं सविदादा विषक्पदो निरहस्तायोर्वरुण मित्रो अर्यमां निरस्मभ्यमनोमतीरराणा प्रेमान् देवा आसाविषः सौभागाय। यत्ता आत्मनि तन्वां घोरमस्ति यद्वाके ते एष प्रतिचक्षाणेव सर्वं तद्वाचापाहन्मो वयं देवस्त्वा सविदासु उदयत्। यस्यापतिं वृषादतिं गोटेधां विधमामुतां विलेढ्यल्ललां यान्तास्मन्ना आसयामसि। मानो विदन् विव्याधिनो मो आभिव्याधिनो विदन् आराच्छारव्या अस्मद्विरोचैरिन्द्रपातय। विश्वं च अस्मच्छरावपतन्तु ये अस्ताये चास्याः दैवैर्मनुष्येष भौममामित्रान् विविध्यता। यो नस्तो यो अराणस्त जात उत निश्चो यो अस्मां अभिदासाति। रुद्रस्य रव्या एतान् मामित्रान् विविध्यतु। यः सपत्नो यो सापत्नो यश्च द्विषञ्छपादिनः। देवास्तं सर्वे धूर्वन्तु ब्रह्मवर्म ममान्तारम्। अदा आरसतु भवतु देवतो मास्मिन् यज्ञे मारुतो मृडता आनः। मानो अवितत विभामोऽस्तिर्मानो विदतु जनाद्वेष्याय। योजसेन्यो अवधो घायो नामुदीराते। इवन्तं मित्रावरुणावस्मद्या आवयतं परे। इतश्च यदमुतश्च यद्वधं वारुणयावय। विमहच्छर्मा यच्छवरे यो यावया वधम्। अनसूर्यमुदायता मृज्योतो हारिमाचाते। गोरोहितस्य वर्णेन तेन त्वा परे दद्मसि। परित्वारोहितैर्वर्णैर्दीर्घायुत्वाय दध्मसि। यथा यमरप असदथो अहारितो भुवात्। या रोहिणीर्देवत्याः गावो या उदरोहिणीः रूपं रूपं वयो वयस्ताभिष्ट्वा परे दध्मसि। सुखे एषते हरिमाणं रोपणाका आसु दध्मसि। अथो हारिद्रवेषते हरिमाणं निदध्मसि। रक्तं जातास्योषधे रामे कृष्णे असिक्नि च। इदं राजनिरजय किलासं फलितं च यत् किलासं च फलितं च निरतो नासजा प्रशात्। आत्वा स्ववितां वर्णपरा शुक्लानि पातयाम्। असीतन्ते प्रलयानामास्थानमसीतं तव। असिक्नेयश्चोषधे निरतो नासजा प्रशात्। अस्थिजस्य किलाजस्य तनोजस्य च यत्त्वचे। दोष्या आकृतस्य ब्रह्माण लक्ष्मश्वेतमानेन सुपर्णो जातप्राथमस्तस्य त्वं वित्तमा आसीत्थ। तदा राजितारोपं चक्रे वनस्पतेन आसुरे चक्रे प्रथमेदं कीलासभेषजमिदं कीलासनाचानम्। सरोपामकरत्वजं सरोपा नामा ते माता सरोपो नामा ते पिता। सरोपकृत्वमोषधे सा सरोप मिदं क्रोधि। श्यामादारोपङ्कराणि पृथिव्याद्यद्भूत इदमोषु प्रसाधय पुनः रूपाणि कल्पय यदग्निरापोदाहत्रविस्तयत्राकृन्बन्धर्मधतो नमांसि तत्रात आहुः परमं जनित्रं तनस्थं विद्वान् परे वृन्धिदक्मन् यद्यर्चर्य देवाते शोचस्साकल्येति यदेवाते जनित्रम् रूढुर्नाम आचरितस्य देवदनस्थं विद्वान् परे वृन्धिदक्मन् यदि शोको यदि वापि शोको यदि वाराज्ञौरोणस्यासे पुत्रः रूढुर्नाम आचरितस्य देवदनस्थं विद्वान् परे वृन्धिदक्मन् सीताया तक्मने ज्योतिषे कृणोमि योऽन्येद्युरुभयद्युरभ्येतृतीयकाय नमो अस्तु तक्मने आरे हेतावस्मस्तु हेतर्दे वासो असत् आरे अस्मायमस्याथ सखासावस्मभ्यामस्तरातस्तखेन्द्रोभगस्तविता चित्रराधाः यूयन्न प्रोतो न पान्मरोतः सूर्यत्वदः शर्मा यच्छत सप्रधाः सुषोचता मृडता मृडया नस्तनोभ्योभयस्तोकेभ्यस्तुति प्रभातो न पान्नमा एवास्तुभ्यं नमस्ते हेतये तपोषे जगृण्मः विद्मते धामा परमं गुहायत्सामुद्रे अन्तर्निहितासनाभिः यान् त्वा देवासृजन्त विस्तुषं गृह्णानासानाय धृष्टुं सा नो मृडविदधे गृह्णाना तस्य एते नमो अस्तु देवि भगामस्यावर्च आदिश्यधि वृक्षादि वस्त्रजं महाबुध्निव पर्वातोज्योक्दृष्ट्वा आस्ताम् एतादे कन्या वधूर्नुधूयतां जमाम् सा मातर्बध्यतां गृहे धो भ्रातरथो पितुः एतादे एकलपारा आजन्तामूते परे दद्मसि ज्योक्दृष्ट्वा आसाता आसेरटसमोऽप्यात् असेतस्य ते ब्रह्माणागस्य पस्तकयस्य च अन्तःकोशमिव जामयोऽपि नश्यामि ते भगं संस्रा विश्वे एदेवावसा रक्षा देवतादित्या जागृतयूजमस्मिन् मेमं तना आभृतभाण्डिना आभिर्मेमं प्रापत्तोरुषेयो वधोयः एव ओ देवा पितरो एजा पुत्रास्तते एतसो मे दृढतेदमुग्धं सर्वे एभ्यो वपरिजतां एतं स्वस्ति एरञ्जनसे एव हाथाम् एदे एवादिविस्थ ए पृथिव्यां ये अन्तरिक्ष ओषाधीषु वसिष्ठप्स्वान्तः ते क्रोणजरसमायोरसमेतमन्यान् परे मृत्युमृत्योन् एषां प्रजाजावतवा नो याजाहुतभागाहुतादश्च देवाः एषां वपञ्च प्रसोभक्तास्तान्वो अस्मै सत्र सदकृणोमि आशानामाजापालेभ्यः अमृतेभ्यः इदं भूतस्याध्यक्षेभ्यो विधेम हविषा वयं य आशानामाजापालस्त्रीयो देवस्तनस्य भूतमेह वक्षतु स्वस्ति मातृपितॄणोऽस्तु स्वस्ति गोभ्योषेभ्यः विश्वं तु भूतं तु विदत्रण्णोऽस्तुद्योगे विदृशेम सूर्यम् इदं जानासो विदधा महद्ब्रह्मा वदिष्यति तत्र ध्रुव्यान्नो दिव्येन प्राणन्ते विरुधाः अन्तरिक्ष आतां स्थामस्त्रान्तसदामिव आस्थानामस्य भूतस्य विदुष्टद्व्यथसो न वा यद्रोदाचेरेजामाने भूमिश्च निरदक्षतम् आर्दन्त तज्जर्वदामुद्रस्य एव स्रोत्याः विश्वामन्यामाभीवारदन्यस्यामधिस्थितम् दिवे च विश्ववे एते पृथिव्यै च अकरण्णमाः हिरण्यवर्णाचायप्पावकाया तु जातस्था वितायास्त्वग्निः या अग्निगर्भन्धरे सुवर्णास्तान आपस्तं स्योना भवन्तु या सान् राजावरुणो यतमध्ये सत्यान् हृदे वपस्सञ्जनानां या अग्निगर्भन्धरे सुवर्णास्तान आपस्तं स्योना भवन्तु शिवे नाम चक्षुषापश्यतापस्वया तन्वोपस्पृशतत्त्वजं मे योजापवकास्तान आपस्तं स्योना भवन्तु यं वीरन्मधो जाता मधुना त्वा खनामसि मधोरधिप्रजा आदादता नो मधो मतस्कृधि जिह्वायाग्रे मधो मे जिह्वा मूले मधुलाकं ममेदः कृतावसो मम चित्तमुपायासि मधुमन्मे निक्रमाणं मधुमन्मे परायाणं वाचा वादा मधुमद्भूया सम्मधू सन्दृतः मधोरत् मधुधरो मधुघान् मधुमत्तरहं मामित्किल त्वं वनाः शाखां मधुमतीमिव परित्वा परिदत्तुणक्षुणा आगामविद्युते यथा मां कामिन्यसो यथा मन्नापागा असाह यदा बद्धन्दाक्षायणायरण्यं तदानि एकाय सुमनस्य मानाः तत्ते भद्रां वर्चासे बलाय दीर्घाय त्वाय सदसा नैनं रक्षां सा चास्ताहन्ते देवानां मोजप्रथमजं एतद् यो बिभर्ति दाक्षायणं हिरण्यं अपान्ते ज्योतिरोजोबलं च वनस्पतीनामदवीर्याणि इन्द्रायवेन्द्रियाण्यति धारयामो अस्मिन् तद्दक्षामाणो बिभरद्धिरण्यं समानां मासामृतमिष्टा वयं संवत्सरस्य प्रजासा विपर्मि इन्द्राग्नि विश्वे देवास्तेनो मन्यन्तां महृणीयमानाः वेनस्तत्पश्यत्परमङ्गुहायत्। यां कल्पयन्ति वहतो मधुवमिव विश्वरूपां हस्ताकृतां चिकित्सवाः साराधे त्वपानदाम एनां श्रीषण्पते नस्वते कर्णिणे कृत्याकृता सम्भूता विश्वरूपां साराधे त्वपानदाम एनां शूद्रकृता राजाकृता स्त्रीकृता श्रीषण्पते नस्वते कर्णिणे कृत्याकृता सम्भूता विश्वरूपां साराधे त्वपानदाम एनां शूद्रकृता राजाकृता स्त्रीकृता ब्रह्मविकृता जायापत्या अणत्येव कर्तारं बन्धुरुच्छतु अनयाहमोषध्याः सर्व अकृत्या आदूदुषं यां क्षेत्रे चक्रुर्यां गोषयां वा ते पुरुषेषु अघमस्त्वघकृते सपथः सपदीयते प्रत्यक्प्रातिप्रहिन्मो यथा अकृत्यागतं हनात् प्रदेजेन आङ्गिरसोऽध्यक्षो न पुरोहितः प्रदेजे कृत्या आकृत्यामून् कृत्या कृतो जहि यस्तोवाचपरेहीति प्रतिकूलमदाय्यम् सङ्कृत्ये विनिवर्तस्वमास्मानिच्छो अनागसाः यस्ते परों चितं दधोरधस्ये वर्भुर्धिया तङ्गच्छ तत्र तेया नमज्ञा आदस्तेयं जनाः ये त्वा अकृत्वाले एभिरे विद्धला अभिचारिणाः शम्भुवे इदं कृत्यादोषाणं प्रतिवर्तपुनस्तरं तेन त्वा स्नपयामसि यद्दुर्भगां प्रश्नापितां मृतवत्सामुपे इमाम् अपे एत सर्वं मत्पापं द्रवेणं मोपातिष्ठतु अपे एतं सर्वं मत्पापं द्रवेणं मोपातिष्ठतु ते पितृभ्यो ददातो यज्ञे वा नामाजगृहुः सन्देस्याः सर्वस्मात् पापादिमामुञ्चन्तु त्वोषाधीः। देवेन सात्पत्र्यान्नामग्राहात् सन्देस्यादभिनिष्कृतात् मुञ्चन्तु त्वा वीरुधो वीर्येण ब्रह्माण ऋग्भिपयासा ऋषीणां यथा भूम्या आरेणुमन्तरिक्षाच्छाभ्रम् एवामत्सर्वन्तर्भूतं ब्रह्माणतमपायते। अपक्रामनानादते विनद्दगर्दभीव कर्तॄन्नक्षस्वेतो नत्ता ब्रह्माणां वीर्यावता अयं पन्था कृत्येति त्वानयामोऽभिप्रहीता प्रदित्वा प्रहिन्मः यथा सोतेनाभियाहि भञ्जत्यनस्वदेव वाहिनी विश्वरूपाकुरूटिनी परा आक्ते ज्योतिरपाधन्ते अर्वागण्यत्रास्मदया न कृणुष्व परे एणेह नवतिन्नाव्याः अते दुर्गा श्रोत्यामाक्षानिष्ठा परे एहि। वाता इव वृक्षाण्यम्रोणेः पातयमागामस्तम्बुरुषमुच्छेष एषां कर्तॄन्निवृत्त्येत कृत्ये प्रजास्त्वाया बोधया कर्तॄन्निवृत्त्येत कृत्ये प्रजास्त्वाया बोधया यान्ते बर्हिर्यां श्मशाने क्षेत्रे कृत्यां वा लकं वा निजग्नुः अग्नौ वा आत्वा गार्हापत्ये विचेरुपाकं सन्तं धीराधरा अनागसम् यस्ते उपाहृतमनोबुद्धन्निखा आतं वैरं सार्यन् वा विदाम कर्त्रं तदे एतु यत आभृतं तत्रास्वा इव विवर्ततां हन्तु कृत्याकृतप्रजां स्वायसा असयः सन्ति नो गृहे विद्माते कृत्ये तथा परुंषे उत्तिष्ठैव परे हेतोऽज्ञाते किमिहेच्छासि ग्रीवास्ति कृत्ये पादौ चापि कृत्स्यामि निर्द्राव इन्द्राग्नि अस्मान् रक्षतां जो प्रजानां प्रजावाति सोमो राजा अधिपां रूढिता च भूतश्चानपता यो मृडयन्तु भवा सर्वावस्थितां पापकृते कृत्याकृते दुष्कृते विद्युतं देवहेतुं यद्येधद्वपदे चतुष्पदे कृत्याकृता सम्भृता विश्वरूपां सेतोष्टापादे भूत्वा पुनः परे हुदुच्छने अभ्याहाक्ताक्ता स्वारङ्कृता सर्वं भरन्ति दुरितं परेहि जानेहि कृत्ये कर्तारं दुहिते वा पितरं स्वं परेहि कृत्ये मातिस्वविद्धस्य एव पदन्नाय मृगस्य मृगयस्तन्नत्वा निकर्तुमर्हति उदहन्ति पूर्वाजनं प्रत्यादायापार इष्वा उत पूर्वस्य निघ्नतो निहन्त्यपार प्रति एतद्धि तृणमेव चोधे एहि यथा ये यथा यस्त्वा जगारतं प्रति अनागो हत्या वै भीमा कृत्ये मानो कामस्तं पुरुषं वधीः यत्रा यत्रा जनिहेता ततस्तोत्था आपयामसि पर्णाल्लघे एयसि भवाम् एतस्ततमजावृता जाले नाभिहिता इव एतस्ततमजावृता जाले नाभिहिता इव सर्वा संलुप्येत कृत्या पुनः कर्त्रे प्रहिन्मसि कृत्याकृतो अवलगिनो अभिनिष्कारेण प्रजा मृणीः कृत्ये मोच्छीषमून् कृत्याकृतो जिहि यथा सूर्यो मुच्यते तमासस्फुररात्रिञ्जः अत्युषसश्च केतून्। एवाहं सर्वं दुर्भूतं कर्तुं कृत्या कृता कृतं हस्ते व्रजोदिरितं जाहामि केन पार्ष्णि आभृते पुरुषस्य केन मां दं केन गुल्फौ केनाङ्गुलीप्यजाने केन कानिकेनोच्छ्रङ्गो मध्यतः कप्रातिष्ठां कस्मान्नुगुल्फावधारावकृण्वन्नस्थेवन्तावत्तारो पुरुषस्य जङ्घे निरुच्चन्यादधक्वा स्वेज्जानो नो सन्धि कवुतच्छेकेता मस्तिष्कामस्य तमोरुणाष्टयं विद्यते संहितान्तं जानुभ्यामूर्धं श्रीधरङ्गबन्धं श्रोणीयदूरुकपदज्जानयाभ्याङ्कुसिन्धं सुदृढं बभूव कदे देवाक्कातमेत आसन्यवरो ग्रीवाश्चिक्षुः पुरुषस्य कतिस्तनो व्यादधुः का फौडो गतिस्कन्धान् गति पृष्टिराचिन्वन्ने गोस्य बाहू समाभरद्वीर्यङ्करभादिति अंशोकोऽस्य तद्देव कुसन्धे अद्यादाधौ कः तद्शीर्षनिकर्ण विमोनादि दक्षाणे मुखम् येषां पुरुत्रा विजयस्यामह्न चतुष्पादो द्विपदो यन्ति यामम् अन्वोरजिह्वामदाधात् पुरोचे मधा महे शिस्राय वाचम् स आवारे वर्त भुवाने त्वन्तरपोवसा आनक्कवतच्छीकेत मस्तिष्कामस्य यतमोललाटं ककाटीकां प्रथमो यः चित्वाचित्यं मन्वो पुरुषस्य दिवं रुरोह कतमः देवः प्रिया प्रियाणि बहुला स्वप्नं सम्बाधतन्द्रियाः आनन्दानुग्रोणन्दांश्च कस्माद्वहति पुरुषः आर्तिरवर्तिर्निरुडो दिक्कुतो न पुरुषे मातिः राध्यसमृद्धिरव्युद्धिर्मतिते कुताः कोऽस्मिन्नापो व्यादधाद्विषो व्रतः पुरो सिन्धुसृत्याय जाताः तीव्र अरुणालोहिनीस्ताम्रधूम्र ऊर्ध्वाव पुरुषे दरश्चेः कोऽस्मिन् रूपमादधात् को ब्रह्माणं च नाम च गातुं कोऽस्मिन् गक्केदिङ्गश्चरित्राणि पुरुषे कोऽस्मिन् ब्राह्मणो यत्प्रो को आपानं व्यानमु समानमस्मिन् को देवोऽधीशिश्राय पुरुषे को अस्मिन् सत्यं कोऽनृतं कुतो मृत्युः कुतो कोऽस्मै वादपर्यादधात् को अस्यायोरकल्पयत् बलं कोऽस्मै प्रायच्छत् को अस्याकल्पयज्जवम् केनापो अन्वादनुत केनाहारकरोद्रुजे वृतं केनान्वै सायं भवन्तादे को अस्मिन् रेतोऽन्यादधात् तन्तुरातायतामिति केनेमां भूमिमुरुणोत् केन पर्याभवद्दिवम् केनाविमह्ना पर्वातान् केन कर्माणि पुरुषः केन पर्जन्यमन्वेद केन सोमं विचक्षणं केन यज्ञं च श्रद्धां च केन अस्मिन् मनाः केन श्रोत्रेयमाप्नोति केनेमं पारमेष्ठिनं केनेमग्निं पुरुषः केन संवत्सरं मामे केन देवाम् अनुक्षेति केन देवाज निर्विचाः केनेदमन्यन्नक्षत्रं केन सत्क्षत्रमुच्यते ब्रह्मादेवाम् अनुक्षेति ब्रह्मदेवाज निर्विचाः ब्रह्मेदमन्यन्नक्षत्रं ब्रह्म सत्क्षत्रमुच्यते केनेयं भूमिर्विहिता केन ज्योरुत्ताराहिता केनेदमूर्ध्वं त्रियक्षान्तरिक्षं विचोहितं ब्रह्माणा भूमिर्विहिता ब्रह्मज्योरुत्ताराहिता ब्रह्मेदमूर्ध्वं त्रियक्षान्तरिक्षं विचोहितं मूर्धानामस्य संसेव्याधर्वाहृदायञ्च यत् मस्तिष्कादूर्ध्वप्रेरायत्पवमानोधीशीर्षतः तद्वाधर्वणस्य रो देवकोशः समब्जितः तत्प्राणो अभिरक्षति शिरो अन्नमधो मनाः। ऊर्ध्वो न सृष्टास्तिर्यङ् सृष्टाः सर्वादज पुरुष आबभूवां परञ्जो ब्रह्माणो वेदेश्च पुरुष उच्यते। यो वेदां ब्रह्माणो वेदामृतेनावृतां पुरं तस्मै ब्रह्मा च ब्राह्माश्च चक्षुप्राणं प्रजां दादुः न वेदं चक्षुर्जहाज न प्राणो जरदः पुरा परञ्जो ब्रह्माणो वेदेश्च पुरुष उच्यते। अष्टाचक्राणवद्वारा देवानां पुरायोध्या तस्यां हिरण्यकोशः स्वर्गो ज्योतिषावृतः तस्मिन् हिरण्ये कोशे त्रयारे त्रिप्रातिष्ठिते तस्मिन् यद्यक्षमा आत्मन्वत्तद्वै ब्रह्मविदो विदुः प्रभ्राजामानां हरिणीं ददाता सम्परे वृतां पुरं हिरण्यये ब्रह्मा विवेश पराजिता। ॐ अयं मे वरुणो मनिस्सापत्नक्षया नो वृषा तेन राभस्तुत्वं शत्रून् प्रमृणीहि दुरस्यतः प्रैणाञ्चणिः प्रमृणाराभस्त्वमणिस्ते अस्तु पर एता पुरस्तात् प्रैणान्नवा आरेन्दवरणेन देवा अभ्याचारमसूराणां स्वस्वाहा। अयं मणिर्वारणो विश्वभेदस्राक्षो हरितो हिरण्यजाः सते तत्रोणधारान् पादयात् पूर्वस्तान् दभ्नुहि ये त्वा द्विषन्ति। अयं ते कृत्यां विदातां पौरुषेयादयं भयात्। अयं द्वादर्वस्मात् पापाद्वारणो वा आरयिष्यते वरणो वा आरयात। अयं देवो वनस्पतेः यक्ष्मोयो अस्मिन्नस्तमो देव यक्ष्मोयो अस्मिन्नाविष्टस्तमो देव आविवरन् स्वप्नं श्रुत्वा यदि पश्य आसि पापं मृगश्रुतिं तिथिधावा ददुष्टां परीक्षवाच्छकुने पपवादादयं मणिर्वारणो वा आरयिष्यते। अरात्यास्त्वा निरुणित्याभिचारादधो भयात् मृत्योरोजयसो वधाद्वारणो वा मृत्योरोजयसो वधाद्वारणो वा आरयिष्यते। यन्मे माता यन्मे पिता भ्रातारो यच्चा मे स्व यदेन चक्रमा भयं ततो नो वारयिष्यते। यन्देवो वनस्पतेः वरणेन प्रव्याजता भ्रातरो या मे सबन्धवः असोर्तण्डजो अप्यागुस्ते यन्त्वाधामन्तमाः अरिष्टोगमरिष्टगुरायुष्मान् सर्वापूरुषः तं मायं वरणो मणिः परे पातु दिशो दिशः। अयं मे वरणुराशिराजा देवो वनस्पतिः स मे शत्रून् विबाधतामिन्द्रो दस्यो निवासूरान्। इमं बिभर्मिवरणमायुष्मान् छदसा आरदः समे राष्ट्रं च क्षत्रं च पशो नोजश्च मे दधत्। यथा वातो वनस्पतीन् वृक्षान् भनक्त्योजास एवा सपत्नान् मे भुङ्क्ति पूर्वान् जातौतापारान् वरणस्त्वाभिरक्षतु। यथा वातश्चाग्निश्च वृक्षान् सातो वनस्पतीन् एवा सपत्नान् मे प्साहि पूर्वान् जातौतापारान् वरणस्त्वाभिरक्षतु। यथा वातेन प्रक्षेण वृक्षास्तेरेण्यर्पिताः एवा सपत्नां तं मम प्रक्षेणे हन्यर्पय पूर्वान् जाताौ उदापारान् वरणस्त्वाभिरक्षतु। यथा वातेन प्रक्षेण वृक्षास्तेरेण्यर्पिताः एवा सपत्नां त्वं मम प्रक्षेणे हन्यर्पय पूर्वान् जाता उदापारान् वरण स्वाभिरक्षतु। तां संरच्यन्ति वरणपराधिष्ठात् पुरायोटः ये एनं पशुदिप्सन्ति ये च आसराटदिप्सवाः। यथा सूर्यो दिभाति यथा आत्मन्ते च आहेदम् एवा मे वरणो मणिकीर्तिं भुजन्यच्छोदे जाता मासमुक्षते जाता समानक्तमाम्। यथा यशश्चन्द्रमश्चादित्येजानचक्षादे एवा मे वरणो मणिकीर्तिं भुजन्यच्छोदे जाता मासमुक्षते सा समानक्तुमाधा। यद पृथिव्यां दधातं जातवे एतसि एवा मे वरणो मणिकीर्तिं भुजन्यच्छोदे जाता मासमुक्षते सा समानक्तुमाम्। यथा यशः कन्यायां दधातं सम्भ्रूते रथे एवा मे वरणो मणिकीर्तिं भुजन्यच्छोदे जाता मासमुक्षतु। यशा सा समानक्तुमाधा यशः कन्यायां दधातं सम्भ्रूते रथे एवा मे वरणो मणिकीर्तिं भुजन्यच्छोदे जाता मासमुक्षते सा समानक्तुमाम्। यथा यशः स्वमपीठे माधुपर्के यथा यशाः एवा मे वरणो मणिकीर्तिं भुजन्यच्छोदे जाता मासमुक्षतु। यशा सा समानक्तुमाम्। यथा यशो अग्निहोत्रे वा षट्कारे यथा यशाः एवा मे वरणो मणिकीर्तिं भुजन्यच्छोदे जाता मासमुक्षतु। यशा सा समानक्तुमाम्। यथा यशो अग्निहोत्रे वा षट्कारे यथा यशाः एवा मे वरणो मणिकीर्तिं भुजन्यच्छोदे जाता मासमुक्षते सा समानक्तुमा। यथा यशो यजमाने दातुं यज्ञाहीतम् एवा मे वरणो मणिकीर्तिं भुजन्यच्छोदे जाता मासमुक्षते सा समानक्तुमा। यथा यशो यजमाने दातुं यज्ञाहीतम् एवा मे वरणो मणिः कीर्तिं भुजन्यच्छोदे जाता मासमुक्षते सा समानक्तुमा। यथा प्रजापातो यथा परमेच्छिनि एवा मे वरणो मणिकीर्तिं भुजन्यच्छोदे जाता मासमुक्षतु। यसा सा समानक्तुमा। यथा यद प्रजापातो यथात्मन् परमेच्छिनि एवा मे वरणो मणिकीर्तिं भुजन्यच्छोदे जाता मासमुक्षतु। यसा सा समानक्तुमाधा देवेष्वमृतं दधेषु सत्यमाहेदम् एवा मे वरणो मणिकीर्तिं भुजन्यच्छोदे जाता मा समुक्षतु। यसा सा समानक्तुमाम्। इन्द्रस्य प्रथमो रथो देवानामपाररथो वरुणस्य तृतीय इत् अहे नाम पमारथस्थाणुमा रदधार्षत्। दर्भस्वचिस्तरुणागमस्तस्य वारपुरुषस्य वाराः रथस्य बन्धूरम् अवस्वेतपदाजाहि पूर्वेण चापारेण च रथस्य बन्धूरम् अवस्वेतपदाजाहि पूर्वेण चापारेण च उदप्लुतमेव दार्वाहे नाम रसं विटं वा रुग्रम् अरङ्घुषो निमज्जोन्मज्ज पुनरब्रवीत्। उदप्लुतमेव दार्वाहे नाम रसं विषं वा रुग्रम्। पैद्वहन्तिकसन्नीलम् पैद्वस्वित्रमुदासितम् पैद्योरधर्व्यास्य रस्तम्बेभेदपृदाक्वाः पैद्वप्रेहि प्रथमो नत्वा वयमेमासि अहेन्व्यस्यतात्पथो येन स्मा वयमेमसि इदं पैद्वो अजायतेदमस्य परायाणम् इमान्यर्वादः पदाख्युघ्नो वाजिनीवतः। सञ्जातन्न विष्पारद्यात् तन्न सञ्जामन्नमो देव जनेभ्यः नमो जनेभ्यः सञ्जातन्न विष्पारद्यात् तन्न सञ्जामते अस्मिन् क्षेत्रे द्वावहे स्त्री च पुमांश्च तावुभावरसम् अरसा स इहाः जो ये अन्ति ये च दूरके घनेन हन्विवृष्टिगमहिं दण्डेनागादम् अघास्वस्येदम्भे उभयो स्वजस्याज इन्द्रो मे हेमघायन्तमहिं पैद्वो आरन्धयत्। पैद्वस्यामन्महे वयं स्थिरस्य स्थिरधाम्नः इमे पश्चावृता आगमप्रदेध्यात आसते नष्टादावो नष्टवीटा हता इन्द्रेण वज्रिणा जघानेन्द्रो जघ्यमा वयम् हता स्थिरश्च राजयोनिपिष्टा सपृता आगमः दर्वेङ्करकृतं स्वत्रं दर्भेत्वा जतञ्जाहि कैरातिका कुमारिका सकाखानतिभेदजम् हिरण्यजेभिरभ्रेभिर्गिरेण वसानोषु आयमा गण्डुवा बिटकृष्ण्यः पाराजितः स वै स्वजस्य जम्भानोभयोर्वृश्चिकस्य च इन्द्रो मे हेमरन्धयन्मित्रस्य वरुणश्च वातापर्जन्यो ओभाम् इन्द्रो मे हेमरन्धयत्पृथागञ्जपृथाक्वम् स्वजन्तरश्च राजङ्कसन्नीलन्दसो नस्यम् इन्द्रो जघान प्रथमं च नेतारामहेतवाम् तेषां दुःख्यमानानाङ्गस्य तेषां सदृशाः संहितिरटाण्यग्रामं पुञ्जिष्ठ एव गर्वारम् सिन्धोर्मद्यं परे चव्यानि जमहेर्विषम् अहीनां सर्वेषां विटम्बरा वहन्तु सिन्धावः हदास्तरश्च राजयोनिपिष्टाः सः पृदागवः ओटाधीनामहं वृण उर्वरे एरिवसाध्वय नयां निर्वातेर्वाहे निरयतु ते विषम् यदग्नौ सूर्ये विषं पृथिव्यामोटाधीरेत् कान्दा विषं कनक्नाकं निरयत्वयतु ते विषम् ये अग्निजावो ओषधिजाहे नां ये अप्सुजा विद्युत्ता आबभूवुः एतान् जातानि बहुधा महान् जतो नागमाक्रामतान् तृतीयम् एतान् जातानि बहुधा महान् तेभ्यः सर्पेभ्यो नमसा विधेम तौ ते नाम अजकन्या कृता जे नाम वा आसी अधस्पदेन ते पदमादा देवी दूषाणम् अङ्गादङ्गात् पृथ्या अवयहृदाजं परिवर्जय अधा आविशस्य यत्तेजो वाचीनन्तते एतु ते आरे आभूद्विषमारोद्विष विषमप्रागवि आग्निर्विषमहेर्निराधात् सोमो निराणेत् संस्टारमन्वागाद्विषमहेरमृत इन्द्रस्योजस्थेन्द्रस्य सहस्थेन्द्रस्य बलंस्थेन्द्रस्य वीर्यं तेन्द्रस्य नृम्णं स्थां जिष्णवे योग आय ब्रह्मयोगैर्वो युनद्वीम् इन्द्रस्योजस्थेन्द्रस्य सहस्थेन्द्रस्य बलंस्थेन्द्रस्य वीर्यहंसेन्द्रस्य नृम्णं स्था जिष्णवे योग आय क्षत्रयोगैर्वो युनद्वीम् इन्द्रस्योजस्थेन्द्रस्य सहस्थेन्द्रस्य बलंस्थेन्द्रस्य वीर्यहंसेन्द्रस्य नृम्णं स्थां जिष्णवे योग आयेन्द्र योगैर्वो युनद्वीम् इन्द्रस्योजस्थेन्द्रस्य सहस्थेन्द्रस्य बलंस्थेन्द्रस्य वीर्यहंसेन्द्रस्य नृम्णं स्थां जिष्णवे योगाय योगैर्वो युनज्मीम् जिष्णवे योग आयाप्सु योगैर्वो युनज्मीम्। जिष्णवे योगाय विश्वानि मा भूतानि उपातिष्ठन्त युक्ता मा आपस्थाम् अग्नेर्भागस्थाम् अपां सुक्रम आपोदे वीर्वर्चो अस्मासु दत्ताम् प्रजापातेर्बोधाम्नात्मे लोकाय साधये इन्द्रस्य भागस्थाम् वरुणस्य भागस्थाम् वरुणस्य भागस्थाम् मित्रावरुणयोर्भागस्थाम् यमस्य भागस्थाम् पितॄणां भागस्थाम् देवस्य च पितुर्भागस्थाम् अपां सुक्रम आपोदे वीर्वर्चो अस्मासु दत्ताम् प्रजापातेर्बोधाम्नात्मे लोकाय साधये यो वा आपोपां भागो स्वान्तर्यादुष्यो देव ये जानः इन्दमदेजामिदं माभ्यमानक्षीं तेन तमभ्यतिसृजामो यो होस्मान् वेष्टि यं वयं द्विष्मः तं बाधेयं तं त्रोटे यानेन ब्रह्माणानेन कर्माणा नया आमेन्यां यो वा आपोपामूर्मिनप्स्वान्तर्यादुष्यो देव ये जानः इदं तमदेजामिदं माभ्यमानक्षीं तेन तमभ्यतिसृजामो यो होस्मान् वेष्टि यं वयं द्विष्मः तं बाधेयं तं त्रोटे यानेन ब्रह्माणानेन कर्माणानयामेन्यां यो वा आपोपां वत्सो स्वा आन्तर्यादुष्यो देव जानः इदं तमदेजामिदं माभ्यमानक्षीं। तेन तमभ्यतिर्जामोजोऽस्मान् वेष्ट्यं वयं विष्णः तं वादेयं तं द्रोणे यानेन ब्रह्माणानेन कर्माणानयामेन्यां यो वा आपोपामृढभोः स्वा अन्तर्यादुष्यो देवैजानः इदं तमतिर्जामिदं माभ्यवानक्षीं तेन तमभ्यतिर्जामोजोऽस्मान् वेष्ट् यं वयं विष्णः तं वाधेयं तं द्रोणे यानेन ब्रह्माणानेन कर्माणानयामेन्यां यो वा आपोपां हिरण्यगर्भोः स्वा अन्तर्यादुष्यो देवैजानः इदं तमतिर्जामि तं माभ्यवानक्षीं तेन तमभ्यतिर्जामोजोऽस्मान् वेष्टि यं वयं विष्णः तं वाधेयं तं तृणे यानेन ब्रह्माणानेन कर्माणानयामेन्यां यो वा आपोपायोत्सान्तर्यादिश्यो देवैजानः इदं दानतिर्जामि तान्माभ्यवानक्षी इदं दान् तान्माभ्यवानक्षी तमभ्यतिर्जामोजोऽस्मान् वेष्टि यं वयं विष्णः यदर्भागीरं सर्वस्मात् ब्रह्मदः समुद्रं गृहेणामृताङ्गानुमपीदनम् अरिष्टाः सर्वाहाय सोमाचानक्षिं च नामामतु अरिप्रा आपो अपारिप्रमस्मत् राष्ट्रदेवदृतं एका प्रतिष्ठप्रियं प्रमलं वहन्तु अरिप्रा आपो अपारिप्रमस्मत् राष्ट्रदेन ओदृतं सुप्रदे एका प्रतिष्ठप्रियं प्रमलं वहन्तु विष्णोक्रमोजपत्नः। ॐ श्रेयो वसीय आयत् सम्भूतं भूतं चित्रकेतुप्रभानाभान् सम्भान् ज्योतिष्मागुस्तेजस्वानातभग्गुस्तपन्नभितपन् रोचनो रोचमानः शोभनः शोभमानः कल्याणः। వనిత భాగ్యంబు దేవర చిత్తము మాకు పని కాదు ఇంక నీ పాదంబులానా ఆ. విసరు అతివలను వలదనదు పాలిండ్లపై కొంగు పచరించదు ఆలవట్టము విసరు అతివలను వలదనదు పాలిండ్లపై కొంగు పచరించదు ఏలాగవును వెంకటేశ నీవే పొడితే ఏలాగవును వెంకటేశ నీవే పొడితే పాలించకున్న నీ పాదంబులాన ఆ వనిత భాగ్యంబు దేవర చిత్తము మాకు పని కాదు ఇంక నీ పాదంబులాన ఆ వనిత భాగ్యంబు దేవర చిత్తము మాకు పని కాదు ఇంక నీ పాదంబులాన. ఓం ధం మంత్రోజో నింజ బభూవామృతా సర్వర్ధామానः సుజన్మా అదబ్ధా సర్భ్రాజమానో హే ఏవ త్రుతో ధర్తాదాధారత్రీణి ఆయో ధర్మాణి ప్రథమ ససాదతతో వపుంష్కృషే పురోణి ధాశ్రయోనం ప్రథమ ఆవివేశాయో వాచమనోదితాంచికేత యస్తే శోకా ఆయతన్వృంధిరే చక్షరద్ధిరణ్యం శుచయో న స్వాహ అత్ర ఆదధేతే అమృతా ఆరిణామాస్మే వస్త్రాణి విష ఏరాయంతాం ప్రేదేతే ప్రాతరం పూర్వ్యంగస్తదస్తద ఆతిష్టంతో అజుర్యం కవిస్సుజస్య మాతరా ఆరిహాణే జామ్యేధుర్యం పతిమేరా ఏథాం తదోషు తే ఏ మహత్ప్రోధుజ్మన్నమः కవిः కావ్యేనా కృణోమి యత్సంయంచ అవభియంత అవభిక్షామత్ర మహి రోధాచక్రే వా వృధేతే సప్తమర్యాదాः కవయస్తదక్షుస్తాసాపిదేకా మభ్యం రోగాత్ ఆయోర్హ స్కంభ ఉపామస్య నీడే పథాం విసర్గి ధరుణే ఏషు తస్థౌ ఉదామృతా సర్వృతాయేమి కృణ్వన్న శూరాత్మ తన్వాహాస్తత్సుమద్గోః ఉత వా శుక్రో రత్నం దధాత్యూర్జయా వా యత్స చాతేహ విర్దాః. ఓం ఇదం విష్ణుర్విచక్రమే త్రేధా నిదదే పదం సమూఢమస్య పాగం సురే. ఓం పూర్ణాహుతిముత్తమాంజుహోతి సర్వం why పూర్ణాహుతిః సర్వమేవాప్నోతి అధో ఇయం why పూర్ణాహుతిః అస్యామేవ ప్రతిష్టతి. ఓం నారాయణాయ విద్మహే వాసుదేవాయ ధీమహి తన్నో విష్ణు ప్రచోదయాత్ స్వాహా. ఓం మహాదేవ్యై చ విద్మహే విష్ణుపత్న్యై చ ధీమహి తన్నో లక్ష్మీ ప్రచోదయాత్ స్వాహా.